यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा यदा भूतपृथग्भावं यदा भूतपृथग्भावम् पृथ महाप्रणक्षमु देदाघात पक्क गाकी गाकि धावतु भावत् भावं यदा भूतपृथग् भावम् एकस्थमनुपश्यति एकस्थ कामिदाघात कामीदाघाता पक साकि महाप्रणक्षमुत् एकस्थमनुपश्यति

బ్రహ్మ సంపద్య దాకి తో తదా మూల శ్లోకానుసారము ఒకటవ చరణంలోని చివరి అక్షము పొల్లు మా రెండవ చరణంలోని మొదటి అక్షము ఏ కలిపి మే అని పలుకుతూ రెండు చరణములు కలిసి పాడాలి इप् मूलश्लोकानुसारं यदा भूतपृथग्भावमेकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा